आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदाशीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेत्ता सर्वा माया बृजम्बनः सर्वबन्धविमुक्ता च रक्षो विध्वंसकारकः परविद्यापरिहार परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेनसहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपीसेनानायकश्च भविष्यश्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्बद्धः बलं मानसिखोज्ज्वल गन्धर्वविद्वातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसूतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियङ्करो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभः पञ्चवक्रो महातपः लङ्किणीभञ्जनः श्रीमान् सिंहिकाप्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वर्धिमैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसङ्घाता महीरावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतपण्डितः चतुर्बाहु दीनबन्धुर्महात्मा भक्तवत्सलः सजीवन्नगाहर्ता सुचिरवाग्मी दृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदाप्रहृत् योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदृष्टो वज्रनको रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघः ब्रह्मास्त्रिनिवारकः प्रार्तध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जामवन्ती प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नाम्ना अष्टोत्तरं शतं यः पठेत् शृणुयान्नित्यं सर्वान् कामान् वाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदाशीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेत्ता सर्वा माया बृजम्बनः सर्वबन्धविमुक्ता च रक्षो विध्वंसकारकः परविद्यापरिहार परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेनसहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा
कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपीसेनानायकश्च भविष्यश्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्बद्धः बलं मानसिखोज्ज्वल गन्धर्वविद्वातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसूतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियङ्करो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभः पञ्चवक्रो महातपः लङ्किणी भञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वर्धिमैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसङ्घाता महीरावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतपण्डितः चतुर्बाहु दीनबन्धुर्महात्मा भक्तवत्सलः सजीवन्नगाहर्ता सुचिरवाग्मी दृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदाप्रहृत् योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदृष्टो वज्रनको रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघः ब्रह्मास्त्रिनिवारकः प्रार्तध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जामवन्ती प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नाम्ना अष्टोत्तरं शतं यः पठेत् शृणुयान्नित्यं सर्वान् कामान् वाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदाशीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेत्ता सर्वा मायावृजम्बनः सर्वबन्धविमुक्ता च रक्षो विध्वंसकारकः परविद्यापरिहार परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेनसहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपीसेनानायकश्च भविष्यश्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्बद्धः बलं मानसिखोज्ज्वल गन्धर्वविद्वातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसूतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियङ्करो
दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभः पञ्चवक्रो महातपः लङ्किणी भञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वर्धिमैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसङ्घाता महीरावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतपण्डितः चतुर्बाहु दीनबन्धुर्महात्मा भक्तवत्सलः सजीवन्नगाहर्ता सुचिरवाग्मी दृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदाप्रहृत् योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदृष्टो वज्रनको रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघः ब्रह्मास्त्रिनिवारकः प्रार्तध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जामवन्ती प्रीतिवर्धनः सीतासमेत्र श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नाम्ना अष्टोत्तरं शतं यः पठेत् शृणुयान्नित्यं सर्वान् कामान् वाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदाशीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेत्ता सर्वा माया बृजम्बनः सर्वबन्धविमुक्ता च रक्षो विध्वंसकारकः परविद्यापरिहार परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेनसहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपीसेनानायकश्च भविष्यश्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्बद्धः बलं मानसिकोज्ज्वल गन्धर्वविद्वातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसूतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियङ्करो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभः पञ्चवक्रो महातपः लङ्किणी भञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वर्धिमैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसङ्घाता महीरावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतपण्डितः
चतुर्बाहु दीनबन्धुर्महात्मा भक्तवत्सलः सजीवन्नगाहर्ता सुचिरवाग्मी दृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदाप्रहृत् योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदृष्टो वज्रनको रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघः ब्रह्मास्त्रिनिवारकः प्रार्तध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जामवन्ती प्रीतिवर्धनः सीतासमेत्र श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नाम्ना अष्टोत्तरं शतं यः पठेत् शृणुयान्नित्यं सर्वान् कामान् वाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदाशीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेत्ता सर्वा मायावृजम्बनः सर्वबन्धविमुक्ता च रक्षो विध्वंसकारकः परविद्यापरिहार परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेनसहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपीसेनानायकश्च भविष्यश्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्बद्धः बलं मानसिखोज्ज्वल गन्धर्वविद्वातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसूतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियङ्करो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभः पञ्चवक्रो महातपः लङ्किणी भञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वर्धिमैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसङ्घाता महीरावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतपण्डितः चतुर्बाहु दीनबन्धुर्महात्मा भक्तवत्सलः सजीवन्नगाहर्ता सुचिरवाग्मी दृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदाप्रहृत् योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदृष्टो वज्रनको रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघः ब्रह्मास्त्रिनिवारकः प्रार्तध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जामवन्ती प्रीतिवर्धनः सीतासमेत्र श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नाम्ना अष्टोत्तरं शतं यः पठेत् शृणुयान्नित्यं
सर्वान् कामान् वाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदाशीता देवी मुद्राप्रदायकः। अशोकवनिकाच्छेत्ता सर्वा माया बृजम्बनः सर्वबन्धविमुक्ता च रक्षो विध्वंसकारकः। परविद्यापरिहार परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः। सर्वग्रहविनाशी च भीमसेनसहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः। पारिजातद्रमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा। कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः। कपीसेनानायकश्च भविष्यश्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान्। सञ्चलद्वालसन्बद्धः बलं मानसिखोज्ज्वल गन्धर्वविद्वातत्त्वज्ञो महाबलपराक्रमः। कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान्। वानरः केसरीसूतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः। विभीषणप्रियङ्करो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः। चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभः पञ्चवक्रो महातपः। लङ्किणीभञ्जनः श्रीमान् सिंहिकाप्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः। सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः। कामरूपी पिङ्गलाक्षो वर्धिमैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः। रामसुग्रीवसङ्घाता महीरावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतपण्डितः। चतुर्बाहु दीनबन्धुर्महात्मा भक्तवत्सलः सजीवन्नगाहर्ता सुचिरवाग्मी दृढव्रतः। कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदाप्रहृत्। योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदृष्टो वज्रनखो रुद्रवीर्यसमुद्भवः। इन्द्रजित्प्रहितामोघः ब्रह्मास्त्रिनिवारकः प्रार्तध्वजाग्रसंवासी सरपञ्जरभेदकः। दशबाहुर्लोकपूज्यो जामवन्ती प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरः। इत्येवं श्रीहनुमतो नाम्ना अष्टोत्तरं शतं यः पठेत् शृणुयान्नित्यं सर्वान् कामान् वाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदाशीता देवी मुद्राप्रदायकः। अशोकवनिकाच्छेत्ता सर्वा माया बृजम्बनः सर्वबन्धविमुक्ता च रक्षो विध्वंसकारकः। परविद्यापरिहार परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः। सर्वग्रहविनाशी च भीमसेनसहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः। पारिजातद्रमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा।
कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपीसेनानायकश्च भविष्यश्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्बद्धः बलं मानसिकोज्ज्वल गन्धर्वविद्वातत्त्वज्ञो महाबलपराक्रमः कारागृहविमोक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसूतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियङ्करो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभः पञ्चवक्रो महातपः लङ्किणीभञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वर्धिमैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसङ्घाता महीरावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतपण्डितः चतुर्बाहु दीनबन्धुर्महात्मा भक्तवत्सलः सजीवन्नगाहर्ता सुचिरवाग्मी दृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदाप्रहृत् योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदृष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघः ब्रह्मास्त्रिनिवारकः प्रार्तध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जामवन्ती प्रीतिवर्धनः सीतासमेत्र श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नाम्ना अष्टोत्तरं शतं यः पठेत् शृणुयान्नित्यं सर्वान् कामान् वाप्नुयात्। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदाशीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेत्ता सर्वा मायावृजम्बनः सर्वबन्धविमुक्ता च रक्षो विध्वंसकारकः परविद्यापरिहार परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेनसहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजात्रद्रमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपीसेनानायकश्च भविष्यश्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्बद्धः बलं मानसिकोज्ज्वल गन्धर्वविद्वातत्त्वज्ञो महाबलपराक्रमः कारागृहविमोक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसूतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियङ्करो
दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभः पञ्चवक्रो महातपः लङ्किणी भञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वर्धिमैनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसङ्घाता महीरावणमर्दनः स्फटिकाभो वागधीशो नव्याकृतपण्डितः चतुर्बाहु दीनबन्धुर्महात्मा भक्तवत्सलः सजीवन्नगाहर्ता सुचिरवाग्मी दृढव्रतः कालनेमी प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदाप्रहृत् योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदृष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघः ब्रह्मास्त्रिनिवारकः प्रार्तध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जामवन्ती प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नाम्ना अष्टोत्तरं शतं यः पठेत् शृणुयान्नित्यं सर्वान् कामान् वाप्नुयात्।